योगेन लभ्यते सौख्यं योगेन वर्धते बलं योगेन हर्यते व्याधिः तस्माद् योगं समाचरेत् साम्प्रतं यः योगं सक्रमेण करिष्यामि। प्रथमः भागे योगस्य सूक्ष्मव्यायामः, अपरस्मिन् भागे धावनं ईषद्धावनं, तृतीयपक्षे आसनानि दण्डसाधनानि वा, अथ चतुर्थे प्राणायामः सञ्चरिष्यामः। सर्वप्रथमः योगः सूक्ष्मव्यायामेन एव अग्रसरे, यतोहि तेन नाडीषु रक्तसंवाहः सम्यक् भञ्जते। अनेनैव देहस्य सर्वाः संयुतयः सकुशलाः भवन्ति। यदि कश्चित् जनः विना एतत् कृत्वा आसनं दण्डसाधनम् आचरति तदा तस्य देहस्य हानिरेव जायते, सः कष्टापन्नः नरः एव भवति। तस्य इति योगस्य प्रथमं सोपानम्। अथ द्वितीयस्तरे धावनम् ईषद्धावनं क्रियां करिष्यामः। तेन देहस्य सर्वे तन्त्राः सजागताः भवन्ति। तेन शरीरः उष्णतां प्रतिक्रियते। यदि अत्रापि कश्चित् नरः विना एतत् कृत्वा आसनं दण्डसाधनम् आचरति तदा तस्य देहस्य सः पीडावतो एव भवति। तस्य कटिप्रदेशे, हस्तपादे सर्वत्र सः पीडाम् अनुभवति। इति योगस्य द्वितीयं सोपानम्। अथ स्वस्थनराः योगेन आरोग्यं प्रतिक्रियते। स्वस्थनराः सर्वमपि क्रियाकलापं धर्मादिकं च कार्यं कर्तुं समर्थाः भवन्ति, यतोहि शरीरमात्रं खलु धर्मसाधनं। धर्मसाधने शरीरमेव एकमाध्यमो वर्तते, येन भवन्तः किमपि कर्तुं शक्नुवन्ति। आरोग्याय सर्वप्रथमम् आरोग्याय महत्त्वपूर्णमेव अस्ति यत् योगः कर्तव्यः, यतोहि उच्यते अपि स्वस्थदेहे एव स्वस्थमस्तिष्को निवसति। अर्थात् धर्मार्थकाममोक्षाणाम् आरोग्यं गुणमुत्तमम्। एतेषु पुरुषार्थचतुष्टयेषु साधनेषु धर्म अर्थ काम मोक्षेषु इदं योगः आरोग्यम् अतीव महत्त्वपूर्णं वर्तते, तस्मात् योगं समभ्यसेत्। इति योगस्य द्वितीयः पक्षः। अथ तृतीयस्तरे यस्मिन् आसनानि दण्डसाधनानि भवन्ति तदपि करिष्यामः। परं योगः इति द्रष्टव्यं यत् तस्य कृते केवलम् आरोग्यमेव न भवति, तस्मात् केवलम् आरोग्यं न प्रतिद्यते। योगस्य बहुविधाः लाभाः सन्ति। तेन शरीरसौष्ठवं, तेन शरीरस्य कान्तिः द्युतिः वर्धते, तेन बुद्धिमपि वर्धते। योगेन नरः परमात्मनम् अभिप्रेति। योगेन व्याधिः रोगान् च हर्यते। योगः सिद्धिमपि प्रतिददाति। योगेन नरः सर्वेषु कार्येषु समर्थाः भवन्ति। अथ योगेन सः सौख्यं सुखमपि आपनोति, चञ्चलम् उपेति। इति योगस्य बहुविधाः लाभाः सन्ति। योगेन स्वचित्तस्य, न तु केवलं स्वचित्तस्य अपि तु देहस्य सर्वे तन्त्राः सन्तुलिताः भवन्ति। सर्वैः योगम् आचरणीयम्। अथ योगस्य तृतीये क्रमे वयं दण्डसाधनम् आसनाञ्च सक्रमेण माध्यमेन भवन्तः कुर्वन्तु। तुम्ही मेरे मंदिर, तुम्ही मेरी पूजा, तुम्ही मेरे मंदिर, तुम्ही मेरी पूजा, तुम्ही देवता हो, तुम्ही देवता हो, तुम्ही मेरे मंदिर,
जैसे फरिश्ता कोई सो रहा हो। तुम ही मेरे मंदिर, तुम ही मेरी पूजा, तुम ही देवता हो, तुम ही देवता हो। कोई मेरी आँखों से देखे तो समझे कि तुम मेरे क्या हो, कि तुम मेरे क्या हो। तुम ही मेरी मंदिर, तुम ही मेरी पूजा, तुम ही देवता हो, तुम ही देवता हो, तुम ही देवता हो, तुम ही देवता हो। Now I would like to call Arishi for performing Natarajasa. The posture of Natarajasa is as done by the army. The basic requirements for doing Chakrasana for the beginners and the peoples of intermediate level is back bending and single leg balancing. For doing back bending, the same exercises as told in the session of Chakrasana. And for stretching of the head and neck, you have to do the same practices as told in this session of Bhujavanasana and stretching. And after this, single leg balancing is also a very important requirement for doing
on a pillar. The beginner can do this practice as done by the Adi. After that, Vrikshasana. These two asanas can help you for getting single leg balancing for doing Chakrasana in advance. Now, I would like to finish this session here.